श्रीगुरुभ्यो नमः। श्रीवेदव्यास अष्टोत्तरशतनामावलि। ॐ वेदव्यासाय नमः। ॐ विष्णुरूपाय नमः। ॐ पाराशर्याय नमः। ॐ तपोनिधये नमः। ॐ सत्यसन्ताय नमः। ॐ प्रशान्तात्मने नमः। ॐ वाङ्मिने नमः। ॐ सत्यवतीसुताय नमः। ॐ कृष्णद्वैपायनाय नमः। ॐ दान्ताय नमः। ॐ बादरायणसंज्ञिताय नमः। ॐ ब्रह्मसूत्रग्रथितवते नमः। ॐ भगवते नमः। ॐ ज्ञानभास्कराय नमः। ॐ सर्ववेदान्ततत्त्वज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ वेदमूर्तिमते नमः। ॐ वेदशाखाव्यसनकृते नमः। ॐ कृतकृत्याय नमः। ॐ महामुनये नमः। ॐ महाबुद्धये नमः। ॐ महासिद्धये नमः। ॐ महाशक्तये नमः। ॐ महाद्युतये नमः। ॐ महाकर्मणे नमः। ॐ महाधर्मणे नमः। ॐ महाभारतकल्पकाय नमः। ॐ महापुराणकृते नमः। ॐ ज्ञानिने नमः। ॐ ज्ञानविज्ञानभाजनाय नमः। ॐ चिरञ्जीविने नमः। ॐ चिदाकाराय नमः। ॐ चित्तदोषविनाशकाय नमः। ॐ वासिष्ठाय नमः। ॐ शक्तिपौत्राय नमः। ॐ सुखदेवगुरवे नमः। ॐ गुरवे नमः। ॐ आषाढपूर्णिमापूज्याय नमः। ॐ पूर्णचन्द्रनिभाननाय नमः। ॐ विश्वनाथस्तुतिकराय नमः। ॐ विश्ववन्द्याय नमः। ॐ जगद्गुरवे नमः। ॐ जितेन्द्रियाय नमः। ॐ जितक्रोधाय नमः। ॐ वैराग्यनिरताय नमः। ॐ शुचये नमः। ॐ जैमिन्यादिसदाचार्याय नमः। ॐ सदाचारसदास्थिताय नमः। ॐ स्थितप्रज्ञाय नमः। ॐ स्थिरमतये नमः। ॐ समाधिसंस्थिताशयाय नमः। ॐ प्रशान्तिदाय नमः। ॐ प्रसन्नात्मने नमः। ॐ शङ्करार्यप्रसादकृते नमः। ॐ नारायणात्मकाय नमः। ॐ स्तव्याय नमः। ॐ सर्वलोकहिते रताय नमः। ॐ अचतुर्वदनब्रह्मणे नमः। ॐ द्विभुजापरकेशवाय नमः। ॐ अफाललोचनशिवाय नमः। ॐ परब्रह्मस्वरूपकाय नमः। ॐ ब्रह्मण्याय नमः। ॐ ब्राह्मणाय नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मविद्याविशारदाय नमः। ॐ ब्रह्मात्मैकत्वविज्ञात्रे नमः। ॐ ब्रह्मभूताय नमः। ॐ सुखात्मकाय नमः। ॐ वेदाब्जभास्कराय नमः। ॐ विदुषे नमः। ॐ वेदवेदान्तपारगाय नमः। ॐ अपान्तरतमोनाम्ने नमः। ॐ वेदाचार्याय नमः। ॐ विचारवते नमः। ॐ अज्ञानसुप्तिबुद्धात्मने नमः। ॐ प्रसुप्तानां प्रबोधकाय नमः। ॐ अप्रमत्ताय नमः। ॐ अप्रमेयात्मने नमः। ॐ मौनिने नमः। ॐ ब्रह्मपदे रताय नमः। ॐ पूतात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ भूतिमते नमः। ॐ भूमिपावनाय नमः। ॐ भूतभव्यभवज्ञात्रे नमः। ॐ भूमसंस्थितमानसाय नमः। ॐ उत्फुल्लपुण्डरीकाक्षाय नमः। ॐ पुण्डरीकाक्षविग्रहाय नमः। ॐ नवग्रहस्तुतिकारकाय नमः। ॐ परिग्रहविवर्जिताय नमः। ॐ एकान्तवाससुप्रीताय नमः। ॐ समाधिनिलयाय नमः। ॐ मुनये नमः। ॐ एकदन्तस्वरूपेण लिपिकारिणे नमः। ॐ बृहस्पतये नमः। ॐ भस्मरेखाविलिप्ताङ्गाय नमः। ॐ रुद्राक्षवलिभूषिताय नमः। ॐ ज्ञानमुद्रालसत्पाणये नमः। ॐ स्मितवक्त्राय नमः। ॐ जटाधराय नमः। ॐ गभीरात्मने नमः। ॐ सुधीरात्मने नमः। ॐ स्वात्मारामाय नमः। ॐ रमापतये नमः। ॐ महात्मने नमः। ॐ करुणासिन्धवे नमः। ॐ अनिर्देश्याय नमः। ॐ स्वराजिताय नमः। इति श्रीवेदव्यास अष्टोत्तरशतनामावली सम्पूर्णम्। वेदव्यासस्तुतिः। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिं। वेदव्यासं स्वात्मरूपं सत्यसन्धं परायणं शान्तं जितेन्द्रियक्रोधं सशिष्यं प्रणमाम्यहम्। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ब्रह्मसूत्रकृते तस्मै वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय नमो भगवतो हरेः। व्यासः समस्तधर्माणां वक्ता मुनिवरेडितः चिरञ्जीवी दीर्घमायुः ददातु जटिलो मम। प्रज्ञाबलेन तपसा चतुर्वेदविभाजकः कृष्णद्वैपायनो यश्च तस्मै श्रीगुरवे नमः। जटाधरः तपोनिष्ठः शुद्धयोगो जितेन्द्रियः कृष्णाजिनधरः कृष्णः तस्मै श्रीगुरवे नमः। भारतस्य विधाता च द्वितीय इव यो हरिः हरिभक्तपरो यश्च तस्मै श्रीगुरवे नमः। जयति पराशरः सूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं भारतममृतं जगत्पिबति। वेदविभागविधात्रे विमलाय ब्रह्मणे नमो विश्वदृशे सकलधृतिहेतुसाधनसूत्रसृजे सत्यवत्यभिव्यक्तिमते। वेदान्तवाक्यकुसुमानि समानि चारुजग्रन्थसूत्रनिचयेन मनोहरेण मोक्षार्थिलोकहितकामनया मुनिर्यः तं बादरायणमहं प्रणमामि भक्त्या। इति श्रीवेदव्यासस्तुतिः।